श्री घटिकाचल हनुमान स्तोत्रम। वीरों में वीर महावीर श्री हनुमंत लाल जी महाराज सर्वशक्तिमान और भगवान श्री राम के परम भक्त हैं, जो कि रामायण महाकाव्य जैसे महाग्रंथ के प्रमुख पात्रों में से एक हैं। ऐसी अनुश्रुति है कि हनुमान जी भगवान शंकर के 11वें अवतार थे, जिन्हें रुद्रावतार भी कहा जाता है। रामायण में वर्णित हनुमान जी का रूप, उनका मुख वानर के समान और शरीर मानव के समान है। शरीर अत्यंत बलिष्ठ और वज्र के समान है। हनुमान जी जनेऊ धारण करते हैं तथा केवल लंगोट का प्रयोग करते हैं। मस्तक पर सोने का मुकुट और शरीर पर कुछ आभूषण धारण करते हैं। हनुमान जी की पूंछ वानर के समान लंबी है और अस्त्र में केवल गदा का प्रयोग करते हैं। हनुमान जी के पिता का नाम केसरी था, इसीलिए इन्हें केसरी नंदन भी कहा जाता है। पवन देव के मुंह बोले पुत्र होने के कारण से मारुति नंदन भी कहा जाता है। मारुति अर्थात पवन अर्थात वायु, इसीलिए इन्हें मारुति नंदन कहा जाता है। महाबली श्री हनुमंत लाल जी महाराज को महावीर के नाम से भी जाना जाता है। सभी संकट से पार लगा देने के कारण से इन्हें संकट मोचन भी कहा जाता है। हनुमान जी को बालाजी और हनुमते नाम से भी जाना जाता है। आज मैं आपको इन्हीं अतुलित बलशाली श्री हनुमान जी का एक ऐसा अत्यंत दुर्लभ स्तोत्र बताने जा रहा हूँ, जिसका नाम है घटिकाचल हनुमान स्तोत्र। यह शक्तिशाली घटिकाचल हनुमान स्तोत्र जीवन से सभी परेशानियों को दूर करने और आपके जीवन की हर बाधाओं से बचाने की शक्ति रखता है। ऐसी मान्यता है कि इस स्तोत्र का नियमित रूप से पाठ करने से भगवान श्री हनुमान भक्त की हर मनोकामना पूरी करते हैं और भक्त का जीवन आनंदमय हो जाता है। तो आइए इस पावन स्तोत्र को श्रद्धा और भक्ति के साथ में श्रवण करते हैं। श्री घटिकाचल हनुमत स्तोत्रम। शंख चक्रधरं देवं घटिकाचलवासिनं योगारूढ़ं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लंघिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्र प्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्री हनुमद्देवार्पणमस्तु। शंखचक्रधरं देवं घटिकाचलवासिनं योगारूढ़ं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लंघिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं
वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं
लंघिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं
चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु।
शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं
पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन् नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं
पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हि आञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं
वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुष्ठं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुष्ठं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहो विराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरोयस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं वालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुष्ठं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्यासु रामभक्तो महाबला श्रीहनुमद्देवार्पणमस्तु।